ध्यानं नारायणः परः यच्छगञ्जच्छकः सर्वं दृश्यते स्वगदेवताम् अन्तर्बहिषदः सर्वं व्याप्य नारायणस्तुतः आनन्दमयं कविकं समुद्रेन्दं विश्वसम्भवं तत्त्वकोशप्रतीकाशकं हृदयं च विदोमुखम् अथो निश्चादस्यान्तिनाभ्यां प्रतिष्ठते ज्वालमालाकुलं भादिविश्वस्य इदं महते सन्ततकुष्ठाभिस्त्रम्बक्त्यागोजन्निवं तस्य अन्ते सुरकं सोक्षं तस्मिन् प्रतिष्ठितं तस्य मध्ये महानज्ञरविश्वाणिज्ञरविश्वतोमुखः स्वग्रभगन्धष्टन्नाहारकविः तिर्यगोर्धमदस्सागिरस्पयस्तस्य सन्तताः सन्तापयतस्वन्देहमातुर्मापाद्रमस्तकः तस्य मध्ये वह्निजकानियोर्धावस्यतः निरतो मध्यस्ताद्युल्लेखे भास्वराडे मीवालसुखपत्तन् वेदाभास्वादिरोमा तस्य आजिकाया मध्ये परमः आत्मावस्यतः सद्रमदवस्सहर्षेन्द्रस्वक्षरः परमेश्वराडे इदकं सत्यं परं ब्रह्मपुरुषं कृष्णपिण्डरम् ऊर्ध्वरेदं निरूपाक्षं विश्वरूपाय वै नमो नमः। ॐ विष्णोनुगं वीरयान् प्रबोधं पार्थिवान् मेरजान्